श्री गणेशाय नमः। श्री हनुमते नमः। अथ श्री हनुमान कवचम्। ओम हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः। पातु प्रतीच्यामक्षघ्न सौम्ये सागरतारकः। ऊर्ध्वं पातु कपिश्रेष्ठः केसरी प्रियनन्दनः। अधस्ताद्विष्णुभक्तस्तु पातु मध्ये च पावनिः। लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरम्। सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः। भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरम्। नेत्रे छायापहारी च पातु नः प्लवगेश्वरः। कपोलो कर्णमूले तु पातु श्रीरामकिङ्करः। नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः। पातु कण्ठे तु दैत्यारिः स्कन्धौ पातु सुरारिजित्। भुजौ पातु महातेजाः करौ च चरणायुधः। नखान्नखान्युधः पातु कुक्षौ पातु कपीश्वरः। वक्ष्यो मुद्रापहारी च पातु पार्श्वे भुजायुधः। लङ्कानिभर्जनः पातु पृष्ठदेशे निरन्तरम्। नाभिं श्रीरामभक्तस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सक्थिनी अतिथिप्रियः। ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः। जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा। मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान्। दिवारात्रौ त्रिलोकेषु सदा गतिसुतोऽवतु। स्थितं व्रजन्तमासीनं पिबन्तं जक्षतं कपिः। लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः। प्रमत्तं वा शयानं गहनेऽम्बुनि। स्थलेऽन्तरिक्षे अग्नौ वा पर्वते सागरे द्रुमे। सङ्ग्रामे सङ्कटे घोरे विराड्रूपधरोऽवतु। डाकिनी साकिनी मारी कालरात्रि मरीचिकाः। शयानां मां विभुः पातु पिशाचो रगराक्षसीः। दिव्यदेहधरो धीमान् सर्वसत्त्वभयङ्करः। साधकेन्द्रावनः शाश्वत पातु सर्वत एव माम्। यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः। स सर्वरूपः सर्वज्ञः सृष्टिस्थितिकरोऽवतु। स्वयं ब्रह्मा स्वयं विष्णुः साक्षात् देवो महेश्वरः। सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि माम्। यस्य शब्दमुपाकर्ण्य दैत्यदानवराक्षसाः देवा मनुष्यास्त्रियञ्चः स्थावरा जङ्गमास्तथा। सभयाभयनिर्मुक्ता भवन्ति स्वकृतानुगाः। यस्यानेककथाः पुण्याः श्रूयन्ते प्रतिकल्पके। सोऽवतात् साधकश्रेष्ठं सदा रामपरायणः। वैधात्रधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलम्। विद्धिं व्याप्तं यथा कीश रूपेणानञ्जनेन तत्। यो विभुः सोऽहमेषोऽहं स्वीयः स्वयमृणो बृहत्। ऋग्जजुः सामरूपश्च प्रणवस्त्रीवृदध्वरः। तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना। अनेकान्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे। समीरणात्मने तस्मै नतोऽस्म्यात्मस्वरूपिणे। नमो हनुमते तस्मै नमो मारुतसूनवे। नमः श्रीरामभक्ताय श्यामाय महते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे। लङ्काविदहनायाथ
महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनादमखध्वंस कारणाय नमो नमः अशोकवनविध्वंस सकारिणे जयादिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेत्रे लङ्काप्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्यवधकर्त्रे च ब्रह्मशस्त्रनिवारये लक्ष्मणाङ्गमहाशक्ति जाताक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरोघ प्रसादाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विसघ्नाय द्विसघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलाग्रास कारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणासा भास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलारवकाराय घोरशब्दकराय च सर्वाग्रिव्याधिसंस्तम्भकारिणे भयहारिणे सदावनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः सेतुबन्धाय ते नमः इति श्री हनुमत्कवचस्तोत्रम् ॐ हं हनुमते नमः। श्री भौमाय नमः। अथ ऋणमोचकमङ्गलस्तोत्रम् ॐ मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्य ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि
त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियवाप्नोति अपरो धनदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम्। ओम। अथ श्री हनुमान कवचम्। ओम हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षघ्न सौम्ये सागरतारकः ऊर्ध्वं पातु कपिश्रेष्ठः केसरी प्रियनन्दनः अधस्ताद्विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलो कर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठे तु दैत्यारिः स्कन्धौ पातु सुरारिजित् भुजौ पातु महातेजाः करौ च चरणायुधः नखान्नखान्युधः पातु कुक्षौ पातु कपीश्वरः वक्ष्यो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानिभर्जनः पातु पृष्ठदेशे निरन्तरं नाभिं श्रीरामभक्तस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः शक्तिनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतोऽवतु स्थितं व्रजन्तमासीनं पिबन्तं जक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तं वा शयानं गहनेऽम्बुनि स्थलेऽन्तरिक्षे अग्नौ वा पर्वते सागरे द्रुमे संग्रामे संकटे घोरे विराड्रूपधरोऽवतु डाकिनी साकिनी मारी कालरात्रि मरीचिकाः शयानां मां विभुः पातु पिशाचोरगराक्षसीः दिव्यदेहधरो धीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः शाश्वत पातु सर्वत एव माम् यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितिकरोऽवतु स्वयं ब्रह्मा स्वयं विष्णुः साक्षात् देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि माम् यस्य शब्दमुपाकर्ण्य दैत्यदानवराक्षसाः देवा मनुष्यास्त्रियञ्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथाः पुण्याः श्रूयन्ते प्रतिकल्पके सोऽवतात् साधकश्रेष्ठं सदा रामपरायणः वैधात्रधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलम् विद्धिं व्याप्तं यथा कीश रूपेणानञ्जनेन तत् यो विभुः सोऽहमेषोऽहं स्वीयः स्वयमृणो बृहत् ऋग्जजुः सामरूपश्च प्रणवस्त्रीवृदध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना
अनेकान्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समीरणात्मने तस्मै नतोऽस्म्यात्मस्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनादमखध्वंस कारणाय नमो नमः अशोकवनविध्वंस सकारिणे जयादिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेत्रे लङ्काप्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्यवधकर्त्रे च ब्रह्मशस्त्रनिवारये लक्ष्मणाङ्गमहाशक्ति जाताक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरोघ प्रसादाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विसघ्नाय द्विसघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलाग्रास कारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणासा भास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतभ्यर्थाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलारवकाराय घोरशब्दकराय च सर्वाग्रिव्याधिसंस्तम्भकारिणे भयहारिणे सदावनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः सेतुबन्धाय ते नमः इति श्री हनुमत्कवचस्तोत्रम् ॐ हं हनुमते नमः श्रीभौमाय नमः अथ ऋणमोचकमङ्गलस्तोत्रम् ॐ मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्य ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा
नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियवाप्नोति अपरो धनदो युवा इति श्री ऋणमोचक मंगलस्तोत्रम् ओम। अथ श्री हनुमान कवचम् ओम हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्या मक्षघ्न सौम्ये सागरतारकः ऊर्ध्वं पातु कपिश्रेष्ठः केसरी प्रियनन्दनः अधस्ताद्विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरम् सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरम् नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलो कर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठे तु दैत्यारिः स्कन्धौ पातु सुरारिजित् भुजौ पातु महातेजाः करौ च चरणायुधः नखान्नखान्युधः पातु कुक्षौ पातु कपीश्वरः वक्ष्यो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानिभर्जनः पातु पृष्ठदेशे निरन्तरम् नाभिं श्रीरामभक्तस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः शक्तिनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतोऽवतु स्थितं व्रजन्तमासीनं पिबन्तं जक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तं वा शयानं गहनेऽम्बुनि स्थलेऽन्तरिक्षे अग्नौ वा पर्वते सागरे द्रुमे संग्रामे संकटे घोरे विराड्रूपधरोऽवतु डाकिनी साकिनी मारी कालरात्रि मरीचिकाः शयानां मां विभुः पातु पिशाचोरगराक्षसीः दिव्यदेहधरो धीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः शाश्वत पातु सर्वत एव माम् यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितिकरोऽवतु स्वयं ब्रह्मा स्वयं विष्णुः साक्षात् देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि माम् यस्य शब्दमुपाकर्ण्य दैत्यदानवराक्षसाः देवा मनुष्यास्त्रियञ्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथाः पुण्याः श्रूयन्ते प्रतिकल्पके सोवतात् साधकश्रेष्ठं
सदा रामपरायणः वैधात्रधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलम् विद्धिं व्याप्तं यथा कीश रूपेणानञ्जनेन तत् यो विभुः सोऽहमेषोऽहं स्वीयः स्वयमृणो बृहत् ऋग्जजुः सामरूपश्च प्रणवस्त्रीवृदध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकान्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समीरणात्मने तस्मै नतोऽस्म्यात्मस्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनादमखध्वंस कारणाय नमो नमः अशोकवनविध्वंस सकारिणे जयादिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेत्रे लङ्काप्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्यवधकर्त्रे च ब्रह्मशस्त्रनिवारये लक्ष्मणाङ्गमहाशक्ति जाताक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरोघ प्रसादाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विसघ्नाय द्विसघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां मन्त्राणां स्तम्भकारिणे पयः पाषाणतरणा कारणाय नमो नमः बालार्कमण्डलाग्रास कारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणासाभास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलारवकाराय घोरशब्दकराय च सर्वाग्रिव्याधिसंस्तम्भ कारिणे भयहारिणे सदावनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः सेतुबन्धाय ते नमः इति श्री हनुमत्कवचस्तोत्रम् ॐ हं हनुमते नमः श्रीभौमाय नमः अथ ऋणमोचकमङ्गलस्तोत्रम् ॐ मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत्
पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्य ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा। महतीं श्रियवाप्नोति अपरो धनदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम्। ओम। अथ श्री हनुमान कवचम्। ओम हनुमान पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्या मक्षघ्न सौम्ये सागरतारकः ऊर्ध्वं पातु कपिश्रेष्ठः केसरी प्रियनन्दनः अधस्ताद्विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरम् सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरम् नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलो कर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठे तु दैत्यारिः स्कन्धौ पातु सुरारिजित् भुजौ पातु महातेजाः करौ च चरणायुधः नखान्नखान्युधः पातु कुक्षौ पातु कपीश्वरः वक्ष्यो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानिभर्जनः पातु पृष्ठदेशे निरन्तरम् नाभिं श्रीरामभक्तस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः शक्तिनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतोऽवतु स्थितं व्रजन्तमासीनं पिबन्तं जक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तं वा शयानं गहनेऽम्बुनि स्थलेऽन्तरिक्षे अग्नौ वा पर्वते सागरे द्रुमे संग्रामे संकटे घोरे विराड्रूपधरोऽवतु डाकिनी साकिनी मारी कालरात्रि मरीचिकाः शयानां मां विभुः पातु पिशाचोरगराक्षसीः दिव्यदेहधरो धीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः शाश्वत पातु सर्वत एव माम् यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितिकरोऽवतु स्वयं ब्रह्मा स्वयं विष्णुः साक्षात् देवो महेश्वरः सूर्यमण्डलगः श्रीदः
पातु कालत्रयेऽपि माम्। यस्य शब्दमुपाकर्ण्य दैत्यदानवराक्षसाः देवा मनुष्यास्त्रियञ्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः। यस्यानेककथाः पुण्याः श्रूयन्ते प्रतिकल्पके सोवतात् साधकश्रेष्ठं सदा रामपरायणः। वैधात्रधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलम् विद्धिं व्याप्तं यथा कीश रूपेणानञ्जनेन तत् यो विभुः सोऽहमेषोऽहं स्वीयः स्वयमृणो बृहत् ऋग्जजुःसामरूपश्च प्रणवस्त्रीवृदध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकान्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समीरणात्मने तस्मै नतोऽस्म्यात्मस्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनादमखध्वंस कारणाय नमो नमः अशोकवनविध्वंस सकारिणे जयादिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेत्रे लङ्काप्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्यवधकर्त्रे च ब्रह्मशस्त्रनिवारये लक्ष्मणाङ्गमहाशक्ति जाताक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरोघ प्रसादाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विसघ्नाय द्विसघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां मन्त्राणां स्तम्भकारिणे पयः पाषाणतरणा कारणाय नमो नमः बालार्कमण्डलाग्रास कारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणासा भास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलारवकाराय घोरशब्दकराय च सर्वाग्रिव्याधिसंस्तम्भ कारिणे भयहारिणे सदावनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः सेतुबन्धाय ते नमः इति श्री हनुमत्कवचस्तोत्रम् ॐ हं हनुमते नमः श्री भौमाय नमः अथ ऋणमोचकमङ्गलस्तोत्रम् ॐ मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च
सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्य ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा। महतीं श्रियवाप्नोति अपरो धनदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम्। ओम।